ॐ अस्मद्गुरुभ्यो नमः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। जय श्रीमन्नारायण। श्रीमद्रामायणे सुन्दरकाण्डे अधा 24 सर्गः। వనభంగమును రాక్షస స్త్రీలు రావణాసురునికి నివేదించడం. తతః పక్షినినాదేన వృక్షభంగస్వనేన చ బభూవస్త్రాస సంభ్రాంతాః సర్వే లంకానివాసినః. తతః పక్షినినాదేన వృక్షభంగస్వనేన చ బభూవస్త్రాస సంభ్రాంతాః सर्वे लङ्कानिवासिनः. विद्रुताश्च भयत्रस्ता विनेदुर्मृगपक्षिणः रक्षसां च निमित्तानि क्रूराणि प्रतिपेदिरे. ततो गतायां निद्रायां राक्षस्यो विकृताननाः तद्वनं ददृशुर्भग्नं तं च वीरं महाकपिं. सता दृष्ट्वा महाबाहुः महासत्त्वो महाबलः चकारसु महाद्रूपं राक्षसीनां भयावहम्. ततस्तं गिरिसङ्काशम् अतिकायं महाबलं राक्षस्यो वानरं दृष्ट्वा पप्रच्छुर्जनकात्मजां. कोऽयं कस्य कुतो वायं किन्निमित्तमिहागतः कथं त्वया सहानेन संवादः कृत इत्युत. आचक्ष्वणो विशालाक्षी मा भूत्तेषु भगे भयम्. संवादमसितापाङ्गे त्वया किं कृतवानयम्. अधा ब्रवीतदा साध्वी सीता सर्वाङ्गसुन्दरी. रक्षसां भीमरूपाणां विज्ञाने मम का गतिः. यूयमेवाभिजानीत योऽयं यद्वा करिष्यति. अहिरेवाह्यहे पादान् विजानाति न संशयः. अहमप्यस्य भीतस्य नैनं जानामि कोऽन्वयम्. वेद्मि राक्षसमेवैनं कामरूपिणमागतम्. वैदेह्यावचनं श्रुत्वा राक्षस्यो विद्रुतादिशः स्थिताः काचिद्गता काश्चित् रावणाय निवेदितम्. रावणस्य समीपे तु राक्षस्यो विकृताननाः विरूपं वानरं भीमम् आख्यातुमुपचक्रमुः. अशोकवनिका मध्ये राजन् भीमवपुः कपिः. सीतया कृतसंवादः तिष्ठत्यमितविक्रमः. न च तं जानकी सीता हरिं हरिणलोचना. अस्माभिर्बहुधा पृष्टा निवेदयितुमिच्छति. वासवस्य भुवेर्दूतो दूतो वै श्रवणस्य वा प्रेषितो वापि रामेण सीतान्वेषणकाङ्क्षया. तेन तद्भुतरूपेण यत्तत् तव मनोहरम् नानामृगगणाकीर्णम् प्रमृष्टम् प्रमदावनम्. न तत्र कश्चिदुद्देशो यस्तेन विनाशितः. यत्र सा जानकी सीता स तेन न विनाशितः. जानकी रक्षणार्थं वा श्रमाद्वा नोपलभ्यते. अथवा कश्रमस्तस्य शैवलेनाभिरक्षिता. चारुपल्लवपुष्पाढ्यम् यं सीता स्वयमास्थिता. प्रवृद्धशंसुपावृक्षः स च तेनाभिरक्षितः. तस्योग्ररूपस्योग्रत्वं दण्डमाज्ञातुमर्हसि. सीता सम्भाषिता येन तद्वनं च विनाशितम्. मनः परिगृहीतां तां तव रक्षो गणेश्वर
कस्सीतामभिजाषेत यो न स्यात्यक्तजीवितः राक्षसीणां वचः श्रुत्वा रावणो राक्षसेश्वरः हुताग्निरिव जज्ज्वाला कोपसंवर्तिते क्षणः तस्य क्रुद्धस्य नेत्राभ्यां प्रापतर्नास्रबिन्दवः दीप्ताभ्यामिव दीपाभ्यां साक्षिषा स्नेहबिन्दवः आत्मनः सदृशान् शूरान् किङ्करान्नाम राक्षसान् व्याधिदेशमहातेजा निग्रहार्थं हनूमतः तेषामशीतिसाहस्रं किङ्कराणां तदस्विनां निर्ययुर्भवनात् तस्मात् कूटमुद्गरपाणयः महोदरा महादंष्ट्रा घोररूपा महाबलाः युद्धाभिमानसः सर्वे हनुमद्ग्रहणोद्यताः ते कपीन्द्रं समासाद्य तोरणस्थमवस्थितम् अभिपेतुर्महावेगाः पतङ्गा इव पावकम् ते गदाभिर्विचित्राभिः परिघैः काञ्चनाङ्गदैः आजग्नुर्वानरश्रेष्ठम् सदैराचादित्यसन्निभैः मुद्गरैः पट्टिशैः शूलैः प्रासतोमलशक्तिभिः परिवार्य हनुमन्तम् सहसा तस्तुरग्रतः हनुमानपि तेजस्वी श्रीमान् पर्वतसन्निभः कृतावाविध्यलाङ्गूलम् ननाद च महास्वनम् स भूत्वा सुमहाकायो हनुमान् मारुतात्मजः दृष्टमास्फोटयामास लङ्काम् शब्देन पूरयन् तस्या स्फोटितशब्देन महता नानुनादिना पेतुर्विहङ्गा गगनात् उच्छैच्छेदमघोषयत् जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेनाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः अर्धयित्वा पुरीं लङ्काम् अभिवाद्य च मैथिलीं समृद्धार्धो गमिष्यामि मिषतां सर्वरक्षसाम् तस्य सन्नादशब्देन ते भवन् भयसङ्गिताः दर्शुश्च हनूमन्तम् सन्ध्यामेघमिवोन्नतम् स्वामि सन्देशनिश्शङ्काः तत्रस्ते राक्षसा कविम् चित्रैः प्रहरणैर्भीमैः अभिपेतुस्ततस्ततः सतैः परिवृतशूरैः सर्वतः स महाबलः आससादाय सम्भीमम् परिघम् तोरणाश्रितम् सतम् परिघमादाय जघानादाचनीचरान् सपन्नगमिवादाय स्फुरन्तम् विनतासुतः विचचाराम्बरे वीरः परिगृह्य च मारुतिः न हत्वा राक्षसान् वीरान् किङ्करान् मारुतात्मजः युद्धकाङ्क्षी पुनर्वीरः तोरणम् समुपाश्रितः ततस्तस्माद्भयान्मुक्ताः कतिचित् तत्र राक्षसाः निहतान् किङ्करान् सर्वान् रावणाय न्यवेदयन् स राक्षसानाम् निहतम् महद्बलम् निशम्य राजा परिवृत्तलोचनः समाधिदेशा प्रतिमम् पराक्रमे प्रहस्तपुत्रम् समरेषु चूर्जयम् स राक्षसानाम् निहतम् महद्बलम् निशम्य राजा परिवृत्तलोचनः समाधिदेशा प्रतिमम् पराक्रमे प्रहस्तपुत्रम् समरेषु दुर्जयम् इत्याशे श्रीमद् रामायणे वाल्मीकिये श्रीमत्सुन्दरकाण्डे 24 सर्गः आपदामपहर्तारम् दातारम् सर्वसम्पदाम् लोकाभिरामम् श्रीरामम् भूयो भूयो नमाम्यहम्। जय श्रीमन्नारायण।